ग्रहणामच्छन्दाम् अनुकूल्यताफलसिद्धिरस्तु आपदां वार्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो नमाम्यहम् तेन सहस्रधारेण पावमान्यपुरन्दमां राजावत्यं पवित्रं क्षीरम् ओम पावमान्यपुरन्दं पारितुण्डायते ओम देवताभ्यो नमः नानाविध विचित्रं परिमलपत्रपुष्पम् अक्षतां समर्पयामि पुष्पैः पूजयामि शुद्धोदकष्टानं समर्पयामि वस्त्रार्थं विघ्नोदार्थं समर्पयामि ओम सुमुखाय नमः ओम एकदन्ताय नमः ओम कपिलाय नमः ओम गजकर्णिकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम बालचंद्राय नमः ओम वक्रतुंडाय नमः ओम शूर्पकर्णाय नमः ओम मेरंबाय नमः ओम स्कंदपुरुषाय नमः नानाविध विचित्रं परिमलपत्रपुष्पक्षां समर्पयामि धूपमाग्रापयामि सूर्य निदानं पेट्टुकोंडि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि मदव्योसानिधि एकदा ब्राह्मणोपहारति एकदैव जमानाम् आयुष्येदो ददाति नीराजनान्तरं शुद्ध आचमनीयं समर्पयामि नमस्करोमि ओम श्री महागणाधिपतये नमः मंत्रपुष्प अक्षिंतलु वेयंడి ओम अक्षिंतलु पूर्व ओम श्री महागणाधिपतये नमः मंत्रपुष्पार्थम आत्मरक्षण नमस्कारार्थम अक्षतां कदलगूडదు मंत्रपुष्पार्थम आत्म शाश्वते सहस्रकोटियुगधारिणे नमः अयं मदं नामस्त्रन्ताय सहस्रमूर्तये सहस्रपादाक्षिरोर्वाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः ओम आप्यायस समेतते ఒకసారి మధుపర్కం ఒకసారి కట్టేనా నుంచి ఇట్లా చూపించి కదిలేసి ఓం అయం మధుపర్కో మధుపర్కో మధుపర్కః ఓం ఏకం ద్వి त्रीणि चत्वारि अयं मधुपर्को मधुपर्को मधुपर्कः तृतीयं प्राश्च अयं मधुपर्को मधुपर्को मधुपर्कः तृतीयं प्राश्च ఇక్కడ కదా అయ్యగారు అమ్మగారు కొట్టిందా హనుమాన్ చిన్నగానే కప్పాలి పెద్దగా కవర్ అయిపోతుంది అనిపిస్తే ఇంకా పెద్దగా ओम अभिवस्त्राः सुजन्नाभिवर्षवान् सुतको पूज्यमानाः अभिचन्द्रावर्तवेद हिरण्याभ्यश्चान्द्रदिनो देव सोमा वस्त्रं समर्पयामि स्वः मध्ये मध्ये पाण्यं पादयोपाद्यं हस्तयोर्घ्यं मुखे आचमनीयं समर्पयामि तदङ्गत्वेन ओम श्री सीतारामचन्द्रस्वामिने नमः मध्ये बेल्लनियो
सावधान लक्ष्मी नारायण चिंतन सावधान वसंत लक्ष्मी वरराज्य लक्ष्मी क्षीराब्धि पुत्री कमल सावधान सुलग्नि सावधान लक्ष्मी नारायण चिंतन सावधान शिवस्य पत्नी गिरिराज पुत्री शची दुरेन्द्र सावधान सुलग्नि सावधान लक्ष्मी नारायण चिंतन सावधान आयुष्यमस्तु आरोग्यमस्तु स्वस्ति सन्मंगलानि ब्रुवन्तो ब्रुवन्तो गृहे धनकनकवस्तु वाहन ऐश्वर्याभिवृद्धिरस्तु शुभगुं शुभं शुभगुं शुभं शुभगुं शुभं पुत्रिका उदपुरन्न दुरुस्वर्चतप्रा अर्चत ओम ओम तूर्प दिशे वो मात तूर्प अजान दिशे वो मात तल दिशे वेलकम दक्षिण दिशे वो मार्जयन्तां उत्तरे दिशे वो मार्जयन्तां ऊर्ध्वे दिशे वो मार्जयन्तां पैकी ऊर्ध्वे दिशे वो मार्जयन्तां येन देवा पवित्रेण आत्मानं पुनरे सदा तेन सहस्रधारेण पवमान्य पुनन्तु मां राजापत्यं पवित्रम् मनोवाञ्छार्थफलसिद्धिरस्तु ओम सुमंगलीर्यं मधुरिमागुं समेतमस्यतां सौभाग्यमस्मै आयुष्येवेन्द्रिये प्रतिष्ठति वसुधानामधेयस्य सकुटुम्बानां कुटुम्बक्षेमस्थैर्यथैर्यवीरविजयारोग्यैश्वर्याभिवृद्ध्यर्थम् इष्टकाम्यार्थफलसिद्ध्यर्थं मनोवाञ्छार्थफलसिद्ध्यर्थं कन्यादानमहं करिष्ये कन्यादानमहं करिष्ये ఒక ప్లేట్ ఇవ్వవా मध्ये अंगवंग कलिंग कांभोज मगडमाणिक्यां मध्ये आदित्यादि नवग्रहाणां इंद्र गोत्रोद्भवस्य चतुस्सागर पर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु वासिष्ठ मैत्र वर्ण कौंडिन्य सत्रया ऋषप्रवरान्विता वसिष्ठया श्रीमद् इक्ष्वाकुल वंशोद्भवाय साक्षात् श्रीमन्नारायण स्वरूपस्य श्री रामचंद्र प्रभुनेवराय चतुस्सागर पर्यन्तं गोब्राह्मणेभ्यः शुभं सीतानाम्नीं कन्यां चतुस्सागर पर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु वासिष्ठ मैत्र वर्ण कौंडिन्य सत्रया ऋषप्रवरान्विता वसिष्ठ गोत्रोद्भवस्य रघुमहाराजवर्मण नप्त्रे वसिष्ठ गोत्रोद्भवस्य त्रिगुणातीतायां श्रीमद् इक्ष्वाकुल वंशोद्भवाय श्रीमन्नारायण तत्त्वस्वरूपिणीं त्रिगुणाधीश्वरीं चन्द्रवंशोद्भवां निमिषोद्भवतीं कन्यां चतुस्सागर पर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु अस्माकं मध्वंशानां मातृवंशानां पितृवंशानां नरकातु उत्तीर्णता विष्णुलोके जिगीषया विष्णुलोके जिगीषया कन्यादान मुहूर्त सुमुहूर्तोस्तु सुमुहूर्तकाले सूर्यादीनां गोदान भूदान हिरण्यदानादि तुभ्यमहं संप्रदते नमः अदृश्य पసుపు కుంకుమ అక్షింతలు వేయండి ఓం పసుపు కుంకుమ అక్షింతలు వేయండి ఓం యోక్త మాంగళ్య దేవతాభ్యో నమః ధ్యాయామి ధ్యానం जातवेदो ममाहिहुपये श्रियं चन्द्रां प्रवासां मिस्सो जलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनी बृहस्पतिं पशुपुस्तानोगुं शन्तनुं असः हिरण्यरूपस्य हिरण्यवर्णः याप्लयोनि सद्याः हिरण्यदाता दत्यन्नमस्मै योक्तमाङ्गल्य देवताभ्यो नमः नानाविध विचित्रान् परिमलान् पत्रपुष्पान् अक्षतां समर्पयामि धूपमाग्रापयामि धूपमाग्रापयामि दीपं दर्शयामि ఒకసారి దీపానికి దండం పెట్టుకోండి धूप दीपानन्तरं शुद्ध आचमनीयं समर्पयामि अतः नैवेद्यं आचमनीयं समर्पयामि नैवेद्यानन्तरं शुद्ध आचमनीयं समर्पयामि ताम्बूलं हिरण्यपात्रं मदोः पूर्णं ददाति मधुव्यवसानेति एकदा ब्राह्मण उपहरति अनन्तरं शुद्ध आचमनीयं समर्पयामि
ఒకసారి చెప్పండి. మాంగళ్యం తంతునామేన లోకరక్షణ హేతునాం కంటే బద్నామి శుభతే త్వంజీవ శరదాం శతం. ఓం యోక్త మాంగళ్య దేవతాభ్యో నమః. నానావిధ విచిత్ర పరిమళ పత్ర పుష్ప హస్తం విపరీతనా. అందరికి పెట్టేసి అక్షింతలు కూడా ఇచ్చేసారు. శతమానం భవతి శతాయత్ పురుషేంద్రియే ఆయుష్యేంద్రియే ప్రతిష్టవే.